केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः। गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्धधारिणे। इदानीं मीमांसा शास्त्रस्य परिचय कथनपुरस्सरं सर्वदर्शन संग्रहे यत् मीमांसा दर्शनमस्ति तस्य कश्चन परिचयः सरलतया संक्षेपेण च क्रियते। मीमांसा दर्शनम् इति शब्दः भवद्भिः श्रुतः। अत्र पदद्वयम् अस्ति। मीमांसा इति एकं पदं, दर्शनम् इति अपरं। भवन्तः जानन्ति दर्शनं शास्त्रम् इति, किन्तु सामान्यतः दर्शनशब्दः शास्त्रशब्दश्च पर्यायत्वेन श्रूयते, किन्तु कश्चन भेदः वर्तते शास्त्रदर्शनशब्दयोः। यथा दर्शनम् इत्युक्तौ यत्र जीवात्मा, परमात्मा, प्रपञ्चः, मोक्षः इत्यादि जीव परमात्म मोक्षादि संबद्ध विषयाः यत्र विचार्यन्ते तस्य दर्शनम् इति व्यवहारः। किन्तु यत्र केवलं उपदेशः भवति, प्रवृत्ति निवृत्ति अन्यतर बोधः भवति अथवा शासनं भवति तस्य शास्त्रम् इति व्यवहारः। अत एव प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तच्छास्त्रमभिधीयते इति शास्त्रलक्षणम् उक्तम्। प्रवृत्ति निवृत्ति अन्यतर बोधकम्, इदं कर्तव्यम् इदं न कर्तव्यम् इत्यादि प्रवृत्तिबोधकं निवृत्तिबोधकं वा यत्र भवति तस्य सामान्यतः शास्त्रम् इति व्यवहारः। किन्तु दृश्यते, ज्ञायते, बोध्यते, ज्ञायते अथवा बोध्यते जीवापरादि विषयाः यस्मिन् तच्च दर्शनं। यथा मीमांसादर्शनं, वेदान्तदर्शनम् इति क्रियते। वेदान्तमीमांसा न्यायदर्शनम् इति अत्र सामान्यतः मोक्षविचारः क्रियते। जीवात्मस्वरूपं, परमात्मस्वरूपं, जगत्स्वरूपम् इत्यादिकं तु क्रियते, अथवा मोक्षसाधनानि इति। किन्तु शास्त्रे सामान्यतः इदं कर्तव्यम् इदं न कर्तव्यम् इति प्राधान्येन विचार्यते। अत एव मीमांसादर्शनम् अथवा वेदान्तदर्शनम् इति कथ्यते। किन्तु साहित्यशास्त्रम् इति कथ्यते, साहित्यदर्शनम् इति व्यवहारः नास्ति। अथवा धर्मशास्त्रम् इति कथ्यते। कुतः? धर्मः बोध्यते तत्र, एवं कर्तव्यम्, इदम् अयं धर्मः अयम् अधर्मः इति तत्र धर्माधर्म विषयक विचारः तत्र क्रियते, अथवा तत्र विधानमपि दृश्यते। अतः धर्मशास्त्रम् इत्येव व्यवहारः। अतः धर्मदर्शनम् इति कुत्रापि नास्ति, अथवा साहित्यदर्शनम् इति नास्ति। भवान् किं पठति इत्युक्तौ अहं धर्मशास्त्रं पठामि इति वदति, साहित्यं पठामि इति। न तु साहित्यदर्शनं पठामि, धर्मदर्शनं पठामि इति न, किन्तु वेदान्तदर्शनं पठामि, वेदान्तशास्त्रं पठामि इत्यपि भवितुम् अर्हति। अतः यत्र दर्शनं भवति तत् सामान्यतः शास्त्रमपि भवति। इत्युक्तौ दर्शनशब्दः व्यापकः। यत्र दर्शनं भवति तत्र शास्त्रमपि भवति, विधानं भवति, इदं कर्तव्यम् इदं न कर्तव्यम् इति विधिः तत्र दृश्यते। इदानीं चार्वाकदर्शनम् इति कथ्यते। चार्वाकैः
जीवात्म परमात्मविचारः कृतः, मोक्षविचारः कृतः, शरीरविच्छेदः एव मोक्षः इति उक्तः। किन्तु अयं सिद्धान्तः अस्माभिः आस्तिकैः नाङ्गीकृतः, अयं विषयः अन्यः। किन्तु चार्वाकदर्शने कश्चन विचारः अस्ति, अयं मोक्षः, इदं मोक्षसाधनं, ऋणं कृत्वा घृतं पिबेत् इत्यादि। किन्तु मोक्षविचारः कृतः, अतः तस्य दर्शनम् इति व्यव चार्वाकशास्त्रम् इति कुत्रापि नास्ति, चार्वाकदर्शनम् इत्येव। अतः दर्शनशास्त्रयोः कश्चन विशेषः वर्तते। मीमांसाशब्दः वस्तुतः पूज्यविचारकः, पूज्यविचारः इत्यर्थः। मानपूजायाम् इति धातुना निष्पन्नः मीमांसाशब्दः विचारार्थकः। मीमांसाशब्दस्य मातुमिच्छा, विचारः इत्यर्थः। विचारो नाम कः इत्युक्तौ विचारोपि निर्णयानुकूलव्यापारः। अतः कुतः पूज्यत्वम् इत्युक्तौ वेदार्थविषयकत्वात् पूज्यत्वं। मीमांसा इत्यस्य वेदार्थविषयकत्वेन पूज्यत्वम्। अतः पूजितविचारवचनः मीमांसाशब्दः इति मीमांसाशब्दस्य अर्थविवरणं क्रियते। अत्र भगवान् महर्षिः जैमिनिः मीमांसासूत्रकारः। यथा भगवान् बादरायणः वेदान्तसूत्राणां रचयिता सूत्रकारः महर्षिः, तद्वत् मीमांसासूत्राणाम् आचार्यः वर्तते, अथवा मीमांसाशास्त्रस्य प्रवर्तकः महर्षिः वर्तते भगवान् जैमिनिः। जैमिनिना 12 अध्यायेषु सूत्राणि सूत्रितानि। जैमिनिसूत्राणि 12 अध्यायेषु सन्ति। अतः तस्य ग्रन्थस्य 12 लक्षणी इति व्यवहारः। लक्षणशब्दः अत्र अध्यायपरः। 12 लक्षणानाम् अध्यायानां समाहारः 12 लक्षणी इति। 12 लक्षणी इति ग्रन्थस्य नामधेयं। तस्य सूत्रग्रन्थस्य भाष्यं वर्तते शबरस्वामिना रचितं। शाबरभाष्यम् इति कथ्यते। शबरेण रचितम् इदं भाष्यम्, अतः शबरभाष्यम् इति, न तु साबरभाष्यं, शबरभाष्यं। तस्य भाष्यस्य पुनः वार्तिकं कृतं कुमारलभट्टपादैः। 12 अध्यायात्मकस्य भाष्यस्य विवरणं नाम वार्तिकं कुमारलभट्टपादैः रचितम्। अतः तत्रापि 12 अध्यायेषु प्रथमाध्यायस्य प्रथमपादस्य भाष्यस्य वार्तिकं भवति श्लोकवार्तिकम् इति। अनन्तरं प्रथम अध्यायस्य द्वितीयपादमारभ्य तृतीयाध्यायान्तं तन्त्रवार्तिकम् इति। अनन्तरं चतुर्थाध्यायमारभ्य 12 आन्तं यद्वार्तिकं तस्य टुप् टीका इति तस्य ग्रन्थस्य नामधेयं। टुप् इत्युक्तौ अनुष्टुप्, संक्षेपः इत्यर्थः। पूर्वं विवरणरूपेण श्लोकवार्तिके तन्त्रवार्तिके च विवरणं कृतं, पुनः अन्ते टुप् टीकायां संक्षेपेण विवरणं दृश्यते वार्तिकग्रन्थे। एवं प्रथमतः सूत्रम्, अनन्तरं भाष्यम्, अनन्तरं वार्तिकम् इत्येवं क्रमेण मीमांसाशास्त्रस्य प्रवृत्तिः। अत्र 12 मीमांसाशास्त्रस्य प्रथमम् उद्देश्यं भवति धर्मविचारः। अतः मीमांसाशास्त्रस्य प्रयोजनम् अपि धर्म एव। विषयः अपि धर्मः, प्रयोजनमपि धर्मज्ञानं। तदुक्तं कुमारलभट्टपादैः श्लोकवार्तिके धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम् इति। अतः मीमांसायाः प्रयोजनं धर्मज्ञानम् इति। अत्र मीमांसा विषये
अन्येषां शास्त्राणाम् अपेक्षया किञ्चित् उत्तरदायित्वम् अधिकं भवति। यतः धर्मः इत्युक्तौ यागादिरेव धर्मः इत्युक्तं। वेदविहितः धर्मः, वेदविहितः धर्मः इत्युक्तौ यागादिरेव। अतः यागादीनाम् अनुष्ठानार्थम् अर्थज्ञानम् अपेक्षितं, वेदार्थज्ञानं। प्रथमतः वेदाध्ययनं, वेदाध्ययन अनन्तरम् अर्थज्ञानं, अर्थज्ञान अनन्तरम् अनुष्ठानम्, अनुष्ठानेन फलसिद्धिः, स्वर्गमोक्षादिफलसिद्धिः इति क्रमः। अतः वेदार्थज्ञानार्थं प्रवृत्तं मीमांसाशास्त्रम्। वेदवाक्यानाम् अर्थतात्पर्यनिर्णयः, धर्मः विषयः इत्युक्तौ धर्मः कः? वेदार्थ एव धर्मः। अतः वेदवाक्यानां तात्पर्यार्थनिर्णयार्थं प्रवृत्तं मीमांसाशास्त्रम्। इदञ्च मीमांसाशास्त्रं वेदेनैव विहितं। मीमांसाशास्त्राध्ययनस्य कर्तव्यत्वं वेदेनैव विहितम्। अतः अस्य वैधत्वं सिद्धं। यथा स्वाध्यायोऽध्येतव्यः इति अध्ययनविधिः, वेदाध्ययनं कर्तव्यम् इति अनेन विधिना विधीयते। स्वाध्यायो अध्येतव्यः इति। स्वाध्यायः इत्यस्य स्वशाखीयः वेदः इत्यर्थः। एवञ्च तस्य अध्ययनं कर्तव्यम् इति अनेन विधिना बोध्यते। स्वाध्यायः इत्यस्य स्वस्य अध्यायः, स्वस्य इत्युक्तौ स्वस्य गुरुपरम्पराप्राप्त अथवा पितृपितामहादि परम्पराप्राप्तः अध्यायः। अध्यायः इत्यस्य अधीयते इत्यध्यायः। तर्हि अधीयते इत्युक्तौ अन्येषां काव्यादीनामपि अध्ययनं क्रियते, अतः तेषामपि अध्यायपदेन गणना स्यात् इत्युक्तौ अध्यायशब्दस्य अधीयते गुरुमुखात् इति विवरणं क्रियते। अतः गुरुमुखात् अध्ययनम् इत्युक्तौ वेदाध्ययनमेव। अत एव अध्ययनं नाम गुरूच्चारण अनूच्चारणरूप अक्षरग्रहणम् अर्थज्ञानपर्यन्तम् इति तस्य विवरणं क्रियते। एवञ्च अर्थज्ञानं विना वेदाध्ययनस्य प्रयोजनं न सम्भवति इति वेदाध्ययनमेव अर्थज्ञानम् आक्षिपति। अथवा अध्ययनं स्वाध्यायोऽध्येतव्यः इत्यनेन वेदाध्ययनं विधीयते। अध्ययनम् इत्यस्य गुरूच्चारण अनूच्चारणरूपम् अक्षरग्रहणम् अर्थज्ञानपर्यन्तम् इत्यर्थः। अर्थज्ञानं कदा सिद्ध्यति? अतः अर्थज्ञानसिद्ध्यर्थम् अर्थज्ञान औपैकतया विचारशास्त्रात्मकम् इदं मीमांसाशास्त्रम् आक्षिपति। अध्ययनविधिरेव आक्षिपति। अध्ययनम् अर्थज्ञानं कदा सिद्ध्यति? यदा विचारशास्त्रस्य अध्ययनं भवति तदा। अतः विचारशास्त्रं नाम मीमांसाशास्त्रं, वेदार्थविचारविषयकं शास्त्रं। विषयकशास्त्राध्ययनं विना वेदवाक्यानां तात्पर्यार्थनिर्णयः न सम्भवति। तर्हि वेदाध्ययनम् इत्युक्तौ साङ्गवेदाध्ययनं विधीयते। षडङ्गसहितः वेदः, तस्य अध्ययनविधिना बोध्यते। यथा वयं जानीमः, शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्च इति षडङ्गानि। यस्य व्याकरणादिज्ञानं वर्तते, सामान्यतः संस्कृतज्ञानं वर्तते, तस्य वेदवाक्यानाम् अर्थज्ञानं सम्भवति खलु। कुतः अस्य मीमांसाशास्त्रस्य अध्ययनं? मीमांसाशास्त्राध्ययनं विनापि वेदवाक्यानाम् अर्थज्ञानं भविष्यति। अतः मीमांसाशास्त्राध्ययनं मास्तु इति कश्चन आक्षेपः वर्तते। कुतः? मीमांसाशास्त्रं किमर्थं प्रवृत्तं? वेदवाक्यानाम् अर्थनिर्णयार्थं। तर्हि अयञ्च अर्थनिर्णयः वेदवाक्यानां व्याकरणादि सामान्यसंस्कृतज्ञानेनापि सिद्ध्यति। यथा रामः शालां गच्छति इति सामान्यवाक्यं। येषां सामान्यसंस्कृतज्ञानम् अस्ति तेषाम् अर्थबोधः भवत्येव।
तद्वत् वेदवाक्यानामपि यथा सहस्रशीर्षा पुरुषः इति एकं वेदवाक्यमस्ति। सहस्र शब्दस्य अर्थः अवगतः अस्ति, शीर्षा इति अस्ति, पुरुषः इति अस्ति। तर्हि वेदवाक्यानाम् अर्थं वयं जानीमः, मीमांसाशास्त्रस्य अपेक्षा नास्ति खलु इत्युक्तौ यदि सामान्यतः यथाश्रुतः अर्थः ज्ञातुं शक्यते, किन्तु वेदवाक्यानां तात्पर्यार्थनिर्णयः मीमांसाशास्त्राधीनः। तत्र निगमनिरुक्तादि व्याकरणादि ज्ञानम् अस्ति चेदपि तात्पर्यार्थनिर्णयः मीमांसाधीनः। यथा तत्र एकं वेदवाक्यं श्रूयते, अक्ताः शर्करा उपदधाति इति एकं वाक्यं, वेदवाक्यम्। अक्ताः शर्कराः उपदधाति इति सामान्यतः एकं वचनम्। अत्र अक्ताः इति अंजिताः इत्यर्थः, जलेन मिश्रिताः इत्यर्थः। अंजनं शर्करा, शर्करा शब्दस्य लोके यथा शर्करा इति अर्थः अस्ति तथा शर्करा शब्दस्य वेदे अर्थो न। यथा लोके शर्करा शब्दस्य शुगर् पदवाच्यः अर्थः, किन्तु अत्र तु शर्करा शब्दस्य मृद्विशेषः, लोष्टनखण्डः इत्यर्थः। यथा लोष्टनखण्डमिश्रित मृद्विशेषः उपदधाति। उपधानं नाम सम्यक् स्थापनं। यथा उदाहरणार्थं यज्ञकुण्डः निर्मीयते, यज्ञकुण्डनिर्माणार्थम् इष्टकाः अपेक्षिताः। सामान्यतः तत्परिचयः अस्माकम् अस्ति। इष्टकानिर्माणं कर्तव्यं। तत्र अग्निचयनप्रकरणे इदं श्रूयते, इदं वचनम्। इष्टकानिर्माणं यथा क्रियते तत् केन क्रियते? मृदा क्रियते। मृदा इत्युक्तौ अत्यन्तं यत् नयस् भवति तेन मृदा इष्टकानिर्माणं न सम्भवति, किन्तु किञ्चित् पाषाणखण्डमिश्रितमृदा तत् सम्यक् निर्मातुं शक्यते। तत्र अंजनं कर्तव्यं। मृदस्ति, इष्टकाः कर्तव्याः। केवल मृदा इष्टका निर्माणं न सम्भवति, किन्तु किम् अपेक्षितं तेन? वदन्तु, किम् अपेक्षितं भवति? केवलं मृदस्ति, मृन्मात्रेण इष्टकानिर्माणं न सम्भवति। तेन सह अन्यः कश्चन पदार्थविशेषः अपेक्षितः। कः सः? जलम् अपेक्षितम् इति वयं सामान्यतः जानीमः। यतः तत् स्नेहः अपेक्षितः। यथा रोटिकानिर्माणं क्रियते, केवलं पिष्टम् अस्ति चेत् रोटिकानिर्माणं न भवति, तेन तत् मेलनं भवेत्, स्नेहः इति कथ्यते। तदर्थं किञ्चित् द्रवद्रव्यम् अपेक्षितम्। अत्रापि किञ्चित् द्रवद्रव्यम् अपेक्षितं, किन्तु तत्र इष्टकाः कर्तव्याः इति विधिर्वर्तते। तत्र तस्मिन् किन्तु किञ्चित् द्रवद्रव्यम् अपेक्षितं, केन द्रवद्रव्येण इति तत्र निर्देशः न कृतः, किन्तु किञ्चित् द्रवद्रव्यं तु अपेक्षितम्। अहं वदामि क्षीरेण कर्तुं शक्यते, द्रवद्रव्यं किञ्चित् अपेक्षितं, क्षीरेण भवतु इति। सः वदति तत् घृतेन इति, अन्यः वदति जलेन इति, अपरः वदति तैलेन इति। इदानीं निर्णयः न जातः, सन्देहः जातः। यदि 10 जनाः सन्ति, 10 द्रवद्रव्याणि वदन्ति, तर्हि केन द्रवद्रव्येण कर्तव्यं? दध्नापि कर्तुं शक्यते, क्षीरेणापि कर्तुं शक्यते, तैलेनापि कर्तुं शक्यते, जलेनापि कर्तुं शक्यते। यानि द्रवद्रव्याणि लोके सन्ति तैः सर्वैरपि अंजनं कर्तुं शक्यते। तर्हि केन द्रवद्रव्येण कर्तव्यम् इति सन्देहे तत्र तेजो वै घृतम् इति किञ्चित् वचनं श्रूयते, वेदवचनं। तत् सन्निधौ अक्ता शर्करा उपदधाति इति उपधानं नाम सम्यक् स्थापनम्, इष्टका निर्माणं। तत्र अंजनसाधनं द्रवद्रव्यं किम् इति सन्देहे तत्सन्निधौ पुनः एकं वेदवचनं श्रूयते, तेजो वै घृतम् इति। तेन तेजो वै घृतम् इत्यनेन घृतस्य स्तुतिः क्रियते। घृतं तेजोविशिष्टं, घृतं तु सामान्यं नास्ति, इदं तेजोविशिष्टम् इति तस्य प्राशस्त्यं कथ्यते। यत् स्तूयते तद्विधीयते इति कश्चन मीमांसाशास्त्रसम्मतः नियमः। यत् स्तूयते तद्विधीयते। अतः अत्र घृतस्य स्तवनात्
घृतं विधीयते इति सामान्यतः ज्ञायते। सर्वे द्रव्यविधयो नियमविधयः इति न्यायेन अत्र द्रव्यं घृतद्रव्यं विधीयते इति अस्य नियमविधित्वम् अङ्गीक्रियते। तथा च घृतेनैव नियमविधिर्नाम अनेनैव कर्तव्यम्, अतः घृतेनैव अञ्जनं कर्तव्यम् इति सिद्ध्यति। अयमर्थः अथवा अयं निर्णयः मीमांसाशास्त्राधीनः। अतः व्याकरणादिसामान्यसंस्कृतज्ञानेन आपाततः ज्ञानं भवति चेदपि यत्र यत्र वेदवाक्यार्थविचारे सन्देहः भवति तत्र निर्णयः सामान्यसंस्कृतज्ञानेन भवितुं नार्हति। अतः अयं निर्णयः विचारशास्त्राधीनः इति इदं मीमांसा अपरपर्याय विचारशास्त्रम् अवश्यम् अध्येतव्यम् इति सिद्ध्यति। एवञ्च अस्य यथा धर्मे वेदः प्रमाणं तथा वेदवाक्यानाम् अर्थनिर्णये मीमांसाशास्त्रं प्रमाणम् इति इदानीं सिद्धं। तदुक्तं कुमारलभट्टपादैः तन्त्रवार्तिके यथा धर्मावबोधस्य प्रमाणं वैदिकं वचः तदर्थनिर्णये हेतुः जैमिनीयं तथैव नः इति। यथा धर्मावबोधस्य प्रमाणं वैदिकं वचः, धर्मे किं प्रमाणम् इत्युक्तौ वेदः, तर्हि वेदवाक्यानाम् अर्थनिर्णये किं प्रमाणम् इत्युक्तौ मीमांसाशास्त्रं। तदर्थनिर्णये हेतुः जैमिनीयं तथैव नः। अस्माकं जैमिनीयं वचनमेव प्रमाणम् इति वेदवाक्यानाम् अर्थनिर्णये मीमांसाशास्त्रमेव प्रमाणम् इति कुमारलभट्टपादैः वेदार्थनिर्णयात्मकस्य अस्य शास्त्रस्य आरम्भः अवश्यं कर्तव्यः, इदं शास्त्रम् अध्येयम् इति निर्णयः बोधितः। एवञ्च मीमांसाशास्त्रे धर्मः कः इत्युक्तौ चोदनालक्षणो अर्थो धर्मः इत्यनेन द्वितीयेन सूत्रेण धर्मलक्षणं सामान्यतः उक्तम्। अस्य सूत्रस्य अयमर्थः वेदबोधितश्रेयस्साधनताकः धर्मः इति। चोदनालक्षणो अर्थो धर्मः, चोदनाशब्दस्य विधिः इत्यर्थः। विधिः वेदस्य एकदेशः, अतः उपलक्षणविधया समग्रस्यापि वेदस्य ग्रहणं भवति इति वेदबोधितः वेदः इत्यर्थः। चोदनालक्षणः, लक्षणशब्दस्य प्रमाणम् इत्यर्थः। एवञ्च चोदनालक्षणं प्रमाणं यस्य सः चोदनालक्षणः। अर्थः, अर्थशब्दस्य श्रेयस्साधनत्वम् इत्यर्थः। एवञ्च वेदबोधितश्रेयस्साधनताकः धर्मः इति धर्मलक्षणम् उक्तं। तर्हि धर्मो नाम कः इत्युक्तौ यागादिरेव धर्मः। तर्हि धर्मः अतीन्द्रियः न तु प्रत्यक्षसिद्धः, किन्तु यागादेरेव धर्मत्वम् उक्तं। तर्हि यागः प्रत्यक्षसिद्धः, यागः धर्मः इति कथ्यते मीमांसकैः। यागस्तु यज्ञशालायां क्रियते, तर्हि यागः प्रत्यक्षसिद्धः, कथं सः अतीन्द्रियः भवितुमर्हति इत्युक्तौ यागः धर्मः चेदपि यागस्य यागत्वेन रूपेण धर्मत्वं नाङ्गीक्रियते, किन्तु यागस्य श्रेयस्साधनत्वेन रूपेण धर्मत्वं। वेदबोधितश्रेयस्साधनताकः धर्मः इति सूत्रकारैः यदुक्तं तत्र यागस्य श्रेयस्साधनत्वेन रूपेण धर्मत्वं, न तु यागत्वेन रूपेण। यागत्वेन तु यागः प्रत्यक्षसिद्धः, किन्तु यागः श्रेयस्साधनम् इत्यत्र वेद एव प्रमाणम्। यथा अग्निहोत्रं जुह्यात् स्वर्गकामः, अग्निहोत्रहोमः स्वर्गसाधनम् इति श्रुतिः वदति। चित्रया यजेत पशुकामः, ज्योतिष्टोमेन स्वर्गकामो अजेत इति ज्योतिष्टोमः स्वर्गसाधनं, सोमयागः स्वर्गसाधनम् इति श्रुतिः वदति। सोमयागस्य स्वर्गसाधनत्वं न प्रत्यक्षसिद्धं, किन्तु अनेनैव वेदवचनेन बोध्यते, अतः अस्माकं प्रमाणम्। अतः यागादेः धर्मत्वं श्रेयस्साधनत्वेन रूपेण, श्रेयस्साधनत्वं तु न प्रत्यक्षसिद्धं। यागः यागत्वेन रूपेण इन्द्रियसन्निकृष्टः, किन्तु यागः श्रेयस्साधनम् इत्ययम् अंशः न प्रत्यक्षसिद्धः। अतः वेदस्य श्रेयस्साधनत्वेन रूपेण
यागादेर्धर्मत्वम् इति वेदस्य आशयः। अत एव उक्तं श्रेयस्साधनता ह्येषां नित्यं वेदात् प्रतीयते ताद्रूप्येण च धर्मत्वं तस्मान्नेन्द्रियगोचरः। तस्मान् न इन्द्रियगोचरः न तत्र द्रव्यक्रिया गुणादीनां धर्मत्वं स्थापयिष्यते तेषाम् इन्द्रियकत्वेपि न ताद्रूप्येण धर्मता इत्यादिना यागादेरेव धर्मत्वम् इत्युक्तम्। एवञ्च 12 अध्यायेषु अयं धर्म एव विचारितः। जैमिनिमहर्षिणा रचिते अस्मिन् 12 लक्षणीग्रन्थे समग्रे अपि धर्म एव विचारितः। किन्तु 12 अध्यायेषु प्रत्येकस्मिन् अध्याये प्रत्येकः एकैकः विषयः विचारितः। प्रथमाध्याये धर्मप्रमाणानि विचारितानि। 12 अध्यायेषु 12लक्षण्यां प्रथमाध्याये यतः मानाधीनामेयसिद्धिः प्रथमतः धर्माख्यः प्रमेयः इति कथ्यते तत्र प्रमाणं वक्तव्यम्। अतः मानाधीनामेयसिद्धिः प्रमाणाधीना प्रमेयसिद्धिः। अतः प्रथमतः धर्मप्रमाणानि प्रथमाध्याये प्रतिपादितानि। तदुक्तं जैमिनी न्यायमालायाम् एवं मीमांसादर्शने यथा सर्वदर्शनसङ्ग्रहे मीमांसादर्शनम् इति कश्चन यः भागः वर्तते तत्र आरम्भतः 12 अध्यायेषु प्रतिपादितानां विषयाणां सङ्ग्रहः कृतः। तत्र विद्यर्थवादस्मृतयो नाम चेति चतुर्विधं प्रथमाध्यायगैः पादैः चतुर्भिर्मानमीरितम्। तत्र विधिः अर्थवादः एवं स्मृतिः तथा नामधेयम् इति 4 पादेषु प्रथमाध्याये 4 पादाः सन्ति। 4 पादेषु क्रमेण प्रथमाध्याये विधेः प्रामाण्यं प्रथमपादे द्वितीयपादे अर्थवादः मन्त्रः इति द्वयोः विचारः कृतः। तृतीयपादे स्मृति आचारयोः प्रामाण्यं चतुर्थपादे नामधेयस्य प्रामाण्यम् इति सामान्यतः प्रथमाध्याये धर्मप्रमाणानि विहितानि। वस्तुतः धर्मे 8 प्रमाणानि इत्युक्तं। विधि अर्थवाद मंत्र स्मृत्याचार नामधेय वाक्यशेष सामर्थ्याख्यानि इति। किन्तु अन्येषां प्रथमतः विधिः अनन्तरं मन्त्रः अर्थवादः अर्थवादमन्त्रयोः द्वितीयपादे विचारः कृतः। तृतीयपादे स्मृतिः इत्यनेन आचारस्यापि ग्रहणं सम्भवति। अनन्तरं चतुर्थपादे नामधेयानां कथं प्रामाण्यम् इति। यथा ज्योतिष्ठोमः इति यागनामधेयम् अग्निहोत्रम् इति कस्यचित् यागस्य नामधेयस्य कथं धर्मे प्रामाण्यम् इति तत्र विचारः कृतः। एवं चतुर्थपादे नामधेयमित्यनेन विद्यर्थवाद मन्त्रनामधेय वाक्यशेष सामर्थ्य इत्यादि अन्येषामपि ग्रहणं सम्भवति। एवञ्च प्रथमाध्याये धर्मप्रमाणानि विचारितानि। एवं द्वितीयाध्याये कर्मभेदः यागादेरेव धर्मत्वम् इत्युक्तं, किन्तु भावनाभेदः एवं तदङ्गतया धर्मभेदः कर्मभेदे प्रमाणान्यपि विचारितानि। तत्र उपोद्घातः कर्मभेदमानं तस्य अपवादगीः प्रयोगभेद इत्येते द्वितीयाध्यायपादगाः इत्यनेन द्वितीयाध्याये 4 पादेषु कर्मभेदः विचारितः। तत्र शब्दान्तर अभ्यास संख्या संज्ञा गुण प्रकरणान्तराणि इति कर्मभेदबोधकानि 6 प्रमाणानि प्रदर्शितानि। इदानीं सामान्यतः परिचयः अत्र क्रियते, अतः ये सुतरां न जानन्ति भवतां बुद्धौ कदाचित् सम्यक् न भवेयुः, तथापि श्रवणमात्रेणापि तस्य स्वरूपज्ञानं तु सम्भवति। अनन्तरं तृतीयाध्याये अङ्गाङ्गिभावः विचार्यते। यतः एकः यागः भवति प्रधानयागः। प्रधानयागसन्निधौ अनेकानि अङ्गानि भवन्ति।
अङ्गयागः इति कथ्यते। अतः अङ्गप्रधानभावनिर्णयः कथं? यथा शरीरं भवति, एवं हस्तः, पादौ, एवं नासिका इत्यादि शरीरस्य अङ्गानि यानि सन्ति, अङ्गाङ्गिभावः वक्तव्यः। तद्वत् यागेपि अङ्गाङ्गिभावः वर्तते। अतः तत्र अङ्गाङ्गिभावनिर्णये तत्रापि प्रमाणानि सन्ति। श्रुति, लिङ्ग, वाक्य, प्रकरण, स्थान, समाख्या इत्येवं 6 प्रमाणानि सन्ति। एतैः प्रमाणैः इदम् अङ्गम्, इदं प्रधानम् अथवा अङ्गी, अङ्गम् अस्मिन् अस्ति इति अङ्गी, अङ्गप्रधानभावः निर्णीयते एतैः प्रमाणैः इति तृतीयाध्याये अङ्गाङ्गिभावनिर्णयः कृतः। शेषशेषीभावः इत्यपि तस्य व्यवहारः। शेषः इत्यस्य अङ्गम् इत्यर्थः। शेषी इत्युक्तौ अङ्गी प्रधानम् इति। एवं चतुर्थाध्याये प्रयोज्यप्रयोजकभावः वर्तते, विचारितः। प्रयोज्यप्रयोजकभावः इत्युक्तौ कस्य प्रयोज्यत्वं, कस्य प्रयोजकत्वम् इति। इदम् अङ्गं किमुद्दिश्य आगतम् इति तत्र विचारः क्रियते। उदाहरणार्थं पुरोडाशकपालेन तुषानुपौपति इति एकं वेदवाक्यं। पुरोडाशकपालः, पुरोडाशः इति किञ्चित् द्रव्यं। पुरोडाशार्थः कपालः, पुरोडाशकपालः। कपालो नाम भग्नः घटः, घटस्य भागः। तत्र पुरोडाशकपालेन तुषानुपौपति। तुषः यः वर्तते, यथा व्रीहीणां यदा अवहननं क्रियते तदनन्तरं तुषाः भवन्ति। तण्डुलाः तुषाः इति। तुषाणाम् उपवापः नाम बहिः निष्कासनं कर्तव्यं। केन साधनेन कर्तव्यम् इति जिज्ञासायां पुरोडाशकपालेन तुषानुपौपति इति वचनं। पुरोडाशार्थं कपालः वर्तते, तेन तुषोपवापः, तुषस्य बहिर्निष्कासनं कर्तव्यम् इति। तर्हि तुषस्य बहिः निष्कासनार्थं, बहिस्थापनार्थम् अयं कपालः नागतः। कपालस्य उद्देश्यं वर्तते पुरोडाशः। पुरोडाशनिर्माणार्थं कपालः आनीतः, किन्तु तत् प्रासङ्गिकरूपेण तत्र तुषस्य आवापः कर्तव्यः, तदर्थं तस्य विनियोगः क्रियते। तत्र पुरोडाशकपालेन तुषानुपौपति इत्यत्र तत्र अङ्गाङ्गिभावः वर्तते, कथं प्रयोज्यप्रयोजकभावः वर्तते वा न वा इति तत्र कथ्यते। पुरोडाशकपालेन इति तृतीया श्रूयते, अतः अङ्गत्वं वर्तते, किन्तु तत्र प्रयोज्यत्वं नास्ति इति विचारः क्रियते। एवं पञ्चमाध्याये क्रमः इत्युक्तौ कुत्रापि यदि अनुष्ठानं क्रियते कश्चन क्रमः अपेक्षितः। इदं प्रथमम्, इदं द्वितीयम्, इदं तृतीयम्, इदं चतुर्थम् इति कश्चन क्रमः आश्रीयते चेदेव प्रयोगः नाम अनुष्ठानं सम्यक् भवति। इदानीं लोकेपि यदि किञ्चित् कर्म क्रियते, प्रतिदिनं वयम् अस्माकं नित्यं कानिचन कार्याणि कुर्मः, तत्र कश्चन क्रमः यदि आश्रीयते तदानीमेव सर्वं कार्यं सम्पत्स्यते। प्रथमतः इदं कर्तव्यं, द्वितीयतः द्वितीयम् इदं, तृतीयम् इदम् इति प्रतिदिनं यदि अस्माकं यदि कश्चन नियतः क्रमः भवति, कस्यापि लोपः न भवति। यदि अद्य एतदेकं अद्य एतत् प्रथमं, श्वः तत् प्रथमं, श्वः एतत् प्रथमम् इति नियतः क्रमः यदि नाश्रीयते, कदाचित् कस्यचित् कर्मणः लोपः अपि स्यात्। किम् अनुष्ठितं किं नानुष्ठितम् इति स्मरणं न भवति, विस्मरणमेव भवति। अतः यदि कश्चन क्रमः नियतरूपेण अङ्गीक्रियते, प्रथमतः इदं कर्तव्यं, द्वितीयम् इदम्, अतः इदानीं तृतीयम् इदं कार्यम्, अतः चतुर्थम् इदमेव इति यः क्रमः आश्रीयते तदानीमेव तस्य अनुष्ठानस्य लोपः न भवति। तदर्थं यदि बहूनि अङ्गानि अनुष्ठेयानि भवन्ति तदा कश्चन क्रमः अवश्यम् अङ्गीकर्तव्यो भवति। अन्यथा मध्ये कानिचन अङ्गानि लुप्तानि भवेयुः अथवा कश्चन लोपः अपि कदाचित् भवेत्। यदि कश्चन नियमः भवति तदानीं लोपो न भवति। इदानीं 20 छात्राः सन्ति,
अयं प्रथमः, अयं द्वितीयः, अयं तृतीयः, अयं चतुर्थः इति यदि क्रमः भवति, भवतां कृते यदि नम्बर् दीयते, यदि दशमः भवति, अनन्तरं कः आगच्छति? एकादशः आगच्छति। यदि नियमः न भवति, कोऽपि कदापि आगन्तुं शक्नोति। तदानीं कस्य जातं कस्य न जातम् इति निर्णयः एव न भवितुं नार्हति। अतः कश्चन क्रमः निर्णीयते। अतः तादृश ई यज्ञादि अनुष्ठाने, अङ्गानाम् अनुष्ठाने तत्सम्बद्धः कश्चन क्रमः अपेक्षितः इति। कीदृशः क्रमः? तादृशक्रमः केन प्रकारेण अङ्गीकर्तव्यः इति अनुष्ठानविषयकः क्रमः पञ्चमाध्याये विचारितः। तत्रापि कानिचन प्रमाणानि सूचितानि। तान्यपि 6: श्रुति, अर्थ, पाठ, स्थान, मुख्य, प्रवृत्त्याख्यानि 6 प्रमाणानि। तत्रापि सामान्यतः ये नियमाः तत्र कृताः। इदानीं तत्र प्रथमं प्रमाणं श्रुतिः इति, द्वितीयं प्रमाणम् अर्थः इति। अर्थानुसारेण क्रमः निर्णीयते। यथा अर्थो नाम प्रयोजनम्। अर्थशब्दस्य अनेके अर्थाः सन्ति। अर्थः नाम अभिधेयः इत्यर्थः। एवम् अर्थशब्दस्य प्रयोजनम् इत्यर्थः। अत्र अर्थशब्दस्य प्रयोजनम् इत्यर्थः। अर्थप्रमाणम् इत्युक्तौ प्रयोजनवशेन क्रमनिर्णयः क्रियते। यथा अग्निहोत्रं जुहोति, यवागुं पचति इति स्वाध्यायक्रमः वर्तते। प्रथमतः अग्निहोत्रं जुहोति इति वाक्यं श्रूयते, तदनन्तरं यवागुं पचति इति द्वितीयं वाक्यं श्रूयते। अत्र यदि प्रथमवाक्यम् अग्निहोत्रहोमबोधकम्, अतः प्रथमवाक्यं प्रथमतः उपस्थितं भवति इति वाक्यस्य अर्थः अग्निहोत्रहोमः। अग्निहोत्रहोमस्य कर्तव्यत्वं विधीयते। प्रथमतः अग्निहोत्रहोमः क्रियते, तदनन्तरं यवागुं पचति इति द्वितीयं वाक्यम्। अनन्तरं द्वितीयवाक्यानुसारेण यवागुपाकः। यवागु नाम द्रव्यम्। अग्निहोत्रे द्रव्यं, यवस्य पाकः। एवञ्च अग्निहोत्रे अनेकानि द्रव्याणि सन्ति। कमपि द्रव्यं स्वीकृत्य अस्माभिः अग्निहोत्रहोमः कर्तव्यः। दध्ना जुहोति, पयसा जुहोति, यवाग्वा जुहोति इत्यादिना यानि द्रव्याणि अस्माकम् उपलब्धानि तैः द्रव्यैः अस्माभिः अनुष्ठानं कर्तव्यं। सामान्यतः पयसा जुहोति प्राधान्येन, क्षीरेण अग्निहोत्रहोमः क्रियते। किन्तु इदानीम् अग्निहोत्रं जुहोति यवागुं पचति इति वाक्यं श्रूयते। अग्निहोत्र यदि यथाश्रितपाठानुसारेण यदि प्रथमतः अग्निहोत्रहोमः अनन्तरं यवागुपाकः इति यदि अङ्गीक्रियते, अनुष्ठानं क्रियते, तर्हि अग्निहोत्रहोमे द्रव्यत्वेन विहितम् अस्ति यवागुपाकः। यदि अग्निहोत्रहोमानन्तरं यदि यवागुपाकः क्रियते, तस्य वैयर्थ्यं स्यात्। अवगतं खलु? अग्निहोत्रहोमे द्रव्यत्वेन विहितः यवागुपाकः। यदि अतः किं कर्तव्यं? प्रथमतः यवागुपाकः कर्तव्यः, तदनन्तरम् अग्निहोत्रहोमः कर्तव्यः। तदानीं तस्य विनियोगः भवति। अग्निहोत्रहोमे द्रव्यं भवति यवागु। यदि अग्निहोत्रहोम अनुष्ठान अनन्तरं यदि यवागुपाकः क्रियते, तर्हि होमानन्तरं क्रियमाणस्य यवागुपाकस्य किमपि प्रयोजनं न स्यात्। एकम् अदृष्टार्थम् इति स्यात्। अपि च अग्निहोत्रहोमे द्रव्यत्वेन विहितत्वात् अग्निहोत्रहोमे द्रव्यान्तरस्य अन्वेषणं कर्तव्यम् इति पुनः तत्रापि दोषः। अतः किं क्रियते? तत्र प्रयोजनवशेन क्रमनिर्णयः अस्माभिः अङ्गीक्रियते। कथं? प्रथमतः यवागुपाकः, अनन्तरम् अग्निहोत्रहोमः इति क्रमः निर्णीयते। उदाहरणार्थम् इदानीं भोजने साम्बार् निर्मीयते। कुतः? भोजनार्थं। भोजने व्यञ्जनत्वेन साम्बार् अस्माभिः निर्मितं। तस्य उपयोगः कुत्र? भोजने। यदि भोजन अनन्तरं यदि साम्बार् निर्मीयते, तस्य किं प्रयोजनं? किमपि प्रयोजनं नास्ति। तस्य भोजनं कृत्वा यदि व्यञ्जनं निर्मीयते, तस्य दृष्टं प्रयोजनं न भवति, अदृष्टं प्रयोजनम् इति वक्तव्यम्। अपि च भोजने इतोपि एकं साधनम् अस्माभिः अन्वेष्टव्यं। व्यञ्जनार्थम् इदं तु न सिद्धं,
पुनः साधनान्तरम् अस्माभिः अन्वेष्टव्यम्। अतः किं कर्तव्यं? भोजनात् पूर्वं प्रथमतः व्यञ्जननिर्माणम् अनन्तरं भोजनकरणम् इति किञ्चित् यदि एवं वाक्यम् अस्ति चेदपि प्रयोजनानुरोधेन तस्य परिवर्तनं कर्तव्यं। प्रथमतः व्यञ्जननिर्माणम् अनन्तरं भोजनानुष्ठानम् इति। कुतः? प्रयोजनानुरोधेन, अन्यथा वैयर्थ्यं स्यात्। भोजनानन्तरं क्रियमाणस्य व्यञ्जनस्य किमपि दृष्टं प्रयोजनं नास्ति इति कृत्वा अदृष्टं प्रयोजनम् इति वक्तव्यम्। अपि च भोजने किमपि साधनान्तरम् अन्वेष्टव्यम् इति दोषद्वयं। तद्वदत्रापि अर्थक्रमानुसारेण, अर्थो नाम प्रयोजनं, प्रयोजनानुरोधेन अत्र क्रमः स्वीक्रियते, अतः तस्य अर्थक्रमः इति कथ्यते। एवमेव अत्र 6 प्रमाणानि सन्ति। अत्र एकम् उदाहरणं दत्तम्। एवम् एतादृशक्रमेण अयं निर्णयः स्वीक्रियते। अतः मीमांसाशास्त्रे सर्वत्रापि एतद् युक्तिसहितं प्रमाणम् अस्माभिः निर्णीयते इति कृत्वा इदं वेदवाक्यानाम् अर्थतात्पर्यनिर्णये हेतुः भवति। अन्यथा वेदवाक्यानाम् अर्थनिर्णयः बाधितो भवति। यदि अर्थनिर्णयः बाधितः स्यात् तर्हि तादृशम् अर्थं स्वीकृत्य अनुष्ठानमपि बाधितं भवति। अनुष्ठाने यदि वैकल्यं भवति तर्हि फलेपि वैकल्यं भवति। अतः तत्र सयुक्तिकं निर्णयं कृत्वा वेदवाक्यानाम् अर्थनिर्णयः कर्तव्यः इति तत्र 12 अध्यायेषु प्रत्येकस्मिन् अध्याये प्रत्येकं धर्म अनुष्ठानसम्बद्धाः विषयाः विमृष्टाः। इदानीं 5माध्याये क्रमः निरूपितः। क्रमनिरूपणार्थं 6 प्रमाणानि अङ्गीकृतानि: श्रुति, अर्थ, पाठ, स्थान, मुख्य, प्रवृत्त्याख्यानि। अनन्तरं 6ष्ठाध्याये अधिकारविचारः। कस्य कर्मणः कः अधिकारी, कस्य यागस्य कः अधिकारी भवति, पुरुषस्य कथम् अधिकारः, स्त्रीणाम् अधिकारः अस्ति न वा, अधिकारः अस्ति चेत् कथम् अधिकारः, कीदृशः अधिकारः इत्येवं रूपेण तत्र 6ष्ठाध्याये अधिकारः विचारितः। एवं 7माध्याये अतिदेशविचारः, सामान्य अतिदेशः। सामान्य अतिदेशः इत्युक्तौ यत् प्रधानं भवति। अतिदेशः इत्युक्तौ भवन्तः जानन्त्येव, अत्र प्रकृतियागः इति कश्चन भवति। तदनन्तरं विकृतियागाः इति बहवः भवन्ति। सामान्यतः सर्वाण्यपि अङ्गानि प्रकृतियागे पठितानि। अनन्तरं तु विकृतियागेषु पुनः तान्येव अङ्गानि न कथ्यन्ते। प्रकृतिवत् कर्तव्यानि इति एकेन वाक्येन समापनं कुर्वन्ति। प्रकृतिवत् विकृतिः कर्तव्या इति अतिदेशस्य स्वरूपम्। अतः कथं प्रकृतिविकृतिभावनिर्णयः? यत्र समग्र अङ्गोपदेशः सा प्रकृतिः, यत्र प्रकृतिविकृतिभावः निर्णीयते तत्र कथम् अङ्गानाम् अतिदेशः, प्रकृतिविकृतिभावनिर्णायकं प्रमाणं किम् इति तत्र सामान्य अतिदेशाध्याये विचारः कृतः। अनन्तरं 8माध्याये अतिदेशविशेषः विचार्यते। तत्रापि यदि सादृश्यम् उभयत्र भवति, अत्र यदि द्रव्यसादृश्यं देवतासादृश्यम् इति सामान्यतः सादृश्यस्य प्रमाणद्वयं। यदि द्रव्यसादृश्यम् अङ्गीक्रियते अस्य यागस्य अङ्गं भवति अथवा सादृश्यं भवति। यदि देवतासादृश्यं क्रियते तर्हि अस्य यागस्य सादृश्यं भवति। तर्हि इदानीम् अस्य यागस्य प्रकृतिः अयं यागो वा देवतासादृश्यम् अत्र अस्ति, द्रव्यसादृश्यम् अत्र अस्ति, तर्हि कीदृशं सादृश्यम् अङ्गीकर्तव्यम् इत्यादि सन्देहे तत्र कस्य सादृश्यस्य प्राबल्यं, कस्य सादृश्यस्य दौर्बल्यम् इत्यादि विशेषविचारः क्रियते इति विशेषातिदेशः 8माध्याये विचारितः। अनन्तरं 9माध्याये ऊहः क्रियते। यथा अग्नये जुष्टं निर्वपामि इति एकः मन्त्रः भवति। तस्य विकृतियागे सूर्ययागः भवति, सौर्ययागः भवति। अयं मन्त्रः प्रकृतिवद्विकृतिः कर्तव्या इति अतिदेशशास्त्रेण विकृतौ अतिदिष्टः भवति मन्त्रः। किन्तु तत्र अग्निपदं वर्तते। आग्नेययागे अग्निः देवता वर्तते, सौर्ययागे सूर्यः देवता वर्तते। अतः अग्निपदस्थाने सूर्यपदं ऊहः क्रियते। अग्नये जुष्टं निर्वपामि इत्यस्य सूर्याय इति पदम् ऊह्यते, तस्य ऊहः इति कथ्यते। अग्नये इति यत् चतुर्थ्यन्तं पदं देवताबोधकम्, अग्नेययागे अग्निः देवता, सौर्ययागे सूर्यः देवता। अतः अग्नये जुष्टम् इत्यत्र सूर्याय जुष्टम् इति तस्य ऊहः क्रियते।
तस्य ऊहः इति तत् कुत्र ऊहः क्रियते, कथम् ऊहः, ऊहप्रमाणानि कानि, ऊहभेदः कथम् इति ऊहाध्याये नवमाध्याये विचारः क्रियते। दशमाध्याये बाधः क्रियते, बाधविचारः क्रियते। कानिचन प्रकृतितः कानिचन अङ्गानि विकृतौ अतिदिष्टानि, किन्तु तेषां प्रयोजनं नास्ति, प्रयोजनाभावात् लोपः क्रियते। लोपः इत्युक्तौ बाधः। उदाहरणं यथा कृष्णलेष्टिः इति कश्चन यागः वर्तते। कृष्णलशब्दस्य सुवर्णतण्डुलम् इत्यर्थः। दर्शपूर्णमासयागस्य विकृतिः भवति कृष्णलेष्टिः। मासयोः द्रव्यं भवति पुरोडाशः। पुरोडाशः नाम व्रीहिप्रकृतिकः। तत्र अथवा चरुः इति भवति। तत्र पुरोडाशस्य प्रकृतिः भवति व्रीहिः। तत्र व्रीहीन् अवहन्ति इति अवहननं विहितं। तस्य अवहननं विहितम्। अवहननं ज्ञायते खलु? अवहननं व्रीहीणां तुषविमोचनं तण्डुलनिष्पत्तिर्वा। यदि व्रीहीणां तण्डुलनिष्पत्तिः प्रकृतौ क्रियते, व्रीहीन् अवहन्ति इति, अवहननं विकृतौ अतिदेशेन आगतं, किन्तु विकृतौ द्रव्यं भवति सुवर्णतण्डुलं। प्राजापत्यं घृते जरुन् निर्वपेत् शतकृष्णलमायुष्कामसि इत्यादि कृष्णलं द्रव्यं। कृष्णलं नाम सुवर्णतण्डुलं। सुवर्णतण्डुले अवहननस्य प्रसक्तिर्न भवति। यथा तण्डुलेषु अवहननम् अपेक्षितं भवति तुषविमोचनार्थं, तथा सुवर्णतण्डुलमेव द्रव्यं। सुवर्णतण्डुले अवहननं नापेक्षितम्। अतः प्रयोजनलोपात् बाधः अङ्गीक्रियते। अवहननस्य प्रकृतितः प्रकृतियागतः आगतस्य अतिदिष्टस्य अवहननस्य विकृतियागे बाधः स्वीक्रियते। कुतः? प्रयोजनाभावात्। एवमेव क्वचित् विकृतौ पाठः वर्तते, अतः प्रत्याम्नानवशात् बाधः इत्यादि बाधविचारः सामान्यतः विचार्यते। दशमाध्याये बाधः विचार्यते। क्वचित् कुत्र बाधः भवति, बाधे किं प्रमाणं, कदा बाधः भवति, बाधस्वरूपं किम् इत्यादि विचारः दशमाध्याये। एवम् एकादशाध्याये तन्त्रम् इति अनेकोद्देशेन सकृदनुष्ठानं तन्त्रेण अङ्गीक्रियते। यदि द्वित्राः यागाः युगपदनुष्ठीयन्ते तदानीं तन्त्रेण पूर्वोत्तर अङ्गानां तन्त्रम् इत्यर्थः। तन्त्रेण अनुष्ठानं सकृदेव अनुष्ठानं क्रियते। एवं तस्य तन्त्रमिति व्यवहारः। तन्त्रमिति परिभाषा, पारिभाषिकं पदं। लोके तन्त्रम् इत्यर्थः अन्यः। इदञ्च तन्त्रम् इति पदं पारिभाषिकं। पारिभाषिकं नाम तत्तत् शास्त्रीयसङ्केतः। यथा गुणः इति वर्तते, गुणः इति गुणशब्दस्य लोके अर्थः अन्यः, व्याकरणशास्त्रे गुणशब्दस्य अर्थः अन्यः, मीमांसाशास्त्रे गुणशब्दस्य अर्थः अन्यः। लोके तु गुणः इत्युक्तौ सद्गुणः दुर्गुणः इति गुणशब्दस्य व्यवहारः। एवं मीमांसाशास्त्रे तु गुणः इत्यस्य अङ्गम् इत्यर्थः, किन्तु व्याकरणशास्त्रे गुणः इति शब्दस्य अर्थः अन्यः। अदेङ्गुणः अत् एङ् च इति एका संज्ञा, अ ए अ एतेषां गुणः इति एका संज्ञा। अतः इदं तन्त्रम् इति पारिभाषिकम्। अतः तस्य परिभाषा इति कथ्यते। परिभाषा नाम शास्त्रीयसङ्केतः, तत्तत् शास्त्रीयमर्यादा। गुणशब्दस्य व्याकरणे यः अर्थः सः व्याकरणशास्त्रे एव। अन्यत्र गत्वा लोके तु गुणः इत्युक्तौ अ ए ओ इति न प्रवर्तते। तद्वत् अत्र पारिभाषिकः शब्दः। एवञ्च एवम् एका 12 अध्याये अन्तिमे अध्याये प्रसङ्गः इति। प्रसङ्गः इत्युक्तौ कथम् उपकारः सिद्ध्यति, अन्यतः उपकारलाभप्रयुक्त अङ्ग अननुष्ठानं प्रसङ्गः इति तत्र विचारः क्रियते। यथा इदानीं राज्ञः गृहं वर्तते, प्यालेस् इति कथ्यते। तत् पुरतः महान् दीपः स्थापितः। दीपः कुतः स्थापितः? राज्ञः गृहस्य गौरवार्थं वा स्थापितः, किन्तु तदर्थं मध्ये यः मार्गे गच्छति पुरतः तस्यापि उपकारः भवति, किन्तु सः गच्छति इति कारणेन सः दीपः न स्थापितः, किन्तु तेन उपकारः अर्थात् प्राप्नोति, अर्थात् सिद्धः इत्यर्थः। तस्य प्रसङ्गः इति, प्रसङ्गात् उपकारः सिद्ध्यति। तत् कुत्र तादृशः प्रसङ्गात् उपकारः सिद्ध्यति, कुत्र न इति तत्र 12 अध्याये विचारः, प्रसङ्गविचारः कृतः। एवं 12 अध्यायेषु प्रत्येकस्मिन् अध्याये प्रत्येकविषयाः सामान्यतः विमृष्टाः इति 12 अध्यायानां सामान्यतः परिचयः उक्तः। अनन्तरं तत्र प्रथमम् अधिकरणं प्रदर्शितं जैमिनिदर्शने।
सर्वदर्शनसङ्ग्रह ग्रन्थस्थ जैमिनिदर्शनम् इति यः भागः वर्तते तस्मिन् अधिक भागे प्रथमाधिकरणं जिज्ञासाधिकरणम् इति तस्य नामधेयम्। अथातो धर्मजिज्ञासा इति सूत्रं, धर्मस्य जिज्ञासा कर्तव्या इति जिज्ञासाधिकरणम् इति प्रतिज्ञा क्रियते। अतः धर्मजिज्ञासा इति तत्र प्रथमतः जिज्ञासाधिकरणं तत्र विवृतं। तस्य सामान्यपरिचयः तत्र ग्रन्थे प्रदर्शितः। तस्य सामान्यस्वरूपम् अग्रे विचारयामः। इदानीम् एतावता मीमांसाशास्त्रस्य महत्त्वं किं, तस्य प्रयोजनं किं, तस्य वैशिष्ट्यं किम् इति ज्ञात्वा अस्माभिः 12 अध्यायेषु के विषयाः विचारिताः इति सामान्यतः अस्माभिः अवगतः। एतावता इदानीं विरम्यते। भरतभुवि परिलसित काव्य मनोज्ञ